नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः तमर्जुने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च निर्विष्टाय च नमो मेढुट्टमाय चेतुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवेकाजिराय च नमः शीघ्राय च शैभ्याय च नम ऊर्म्याय च वस्वम्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमो वर्वर्याय च खल्याय च नमः श्लोक्याय च वधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आजुषेनाय च आसुरथाय च नमः शूराय च वभिन्धते च नमो वर्मिने च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रभृशाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने च धीमते च नमस्तीक्ष्णे च वेजायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वस्याय च नमः काट्याय च नेप्याय च नमः